दशमस्कन्धः अथ नवतितमोऽध्यायः ராகம் மத்தியமாவதி. அதுக்கப்புறமா மகிஷி கீதம் அப்படின்னு ஒரு கீதம். அதுக்கு நம்ம கரகரப்பிரியா ஆரம்பிக்கிறோம். ஸ்ரீசுக உவாச்ச சுகம் ஸ்வபுர்யாம் நிவசன் துவாரகாயாம் ஸ்ரீயப்பதிஹி சர்வ சம்பத் சம்ருத்தாயாம் ஜுஷ்டாயாம் வ்ருஷி புங்கவே ஸ்ரீபிச்சோத்தம வேஷாபிஹ நவயௌவன காந்திபிஹ கந்துகாதிபிரன்மேஷு क्रीडन्ति विस्तरिद्युभिः नित्यं सङ्कुलमार्गायाम् अदच्युद्भिर्मतङ्गजैः स्वलङ्कृतैर्पटैरश्वैः ऋतैश्च कनकोज्ज्वलैः उद्यान उपवनाढ्यायां पुष्पितद्रुमराजिषु निर्विशद्भृङ्गविहगैः नादितायां समन्ततः रेमे षोडशसहस्रपत्नीनामेकवल्लभः तावद्विचित्ररूपोऽसु तद्गृहेषु महर्दिषु प्रोत्पुल्ल उत्पलकल्हार कुमुदाम्भोजरेणुभिः वासिदामलतो येषु कूचद्विजकुलेषु च विजहारविगाघ्याम्बो हृदिनीषु महोदयः कुचकुङ्कुमलिप्ताङ्गः परिरब्धश्च योषिताम् उपगीयमानो गन्धर्वैः मृदङ्गपनवानकान् वादयद्भिर्मुदा स्त्रीणां सूतमागतवन्दिभिः शिच्यमानो अच्युतस्ताभिः असन्तिभिः स्मरेचकैः प्रतिसिञ्चन् विचिक्रीडे क्षीभिर्यक्षराडिव ताक्लिन्नवस्तविवृतोरुकुजः प्रदेशाः सिञ्चन्त्य उद्धृतबृहत्कबरः प्रसूताय कातं स्म रेचकजिहीरशयोपगुह्य जातस्मरोत्सवलसद्वदनाविरेजुः कृष्णस्तु तत् स्तनविषञ्चित कुङ्कुमस्रक् क्रीडाभिशङ्क दुतकुन्तलवृन्दबन्धः सिञ्चन्मुहुर्युवतिभिः प्रतिशिच्यमानो रेमे करेणुभिर्लिवे भवतिः परीतः नटानां नर्तकीनां च गीतवाद्योपजीविनां क्रीडालङ्कारवासांसि कृष्णोदातस्य च स्त्रियः कृष्णस्यैवं विकरतो गात्यालापेक्षितस्पितैः नर्मश्वेलिपरिष्वङ्गैः स्त्रीणां किल हृतादियः ऊचुर्मुकुन्दैकदियो गिर उन्मत्तवज्जडं चिन्तयन्त्योरविन्दाक्षं तानि मे गदशृणु महिष्य ऊचुः कुररि विलपसि त्वं वीतनिद्रा न शेषे स्वपिति जगति रात्र्याम् ईश्वरो गुप्तबोधः पयमिव सखि कच्चित् गाढन भिन्नचेता नलिन नयनः सोदारलीलेक्षितेन नेत्रे निमीलयसि नक्तमदृष्टबन्धुः त्वं रोरवीषि करुणं बत चक्रवाकी दास्यं गदा वयमिवाच्युतपादजुष्टा किं वा स्रजं स्पृगयसे कबरेण वोढुम् भो भो सदा निष्टनसे उदन्वत् अलब्धनिद्रादिगतप्रजागरः किं वा मुकुन्दापहृदात्पलाञ्छनः प्राप्तां दशां त्वं च गतो दुरत्ययां त्वं यक्ष्पणा बलवतासि गृहीत इन्दो क्षीणस्तमोन निजदीतिदिपि क्षिणोषि कच्चिन्मुकुन्दगतितानि यथा वयं त्वं विस्मृत्य भो स्थगितगीरुपलक्ष्यसेनः किन्त्वा आचरितमस्माभिः मलयानि न ते प्रियो गोविन्दापाङ्गनिर्भिन्ने हृदि रयसि न स्मरं मेघश्रीमन्त्वमसि दयितो यादवेन्द्रस्य नूनं श्रीवत्साङ्कं वयमिव भवान् ध्यायति प्रेमबद्धः अत्युत्कण्ठः शबलहृदयोस्मद्विदो बाष्पधाराया स्मृत्वा विसृजसि मुहुः दुःखदः तत्प्रसङ्गः प्रियरावपदानि भाषसे मृतसञ्जीविकया नया गिरा करवाणि किमद्य ते प्रियम् पदमे वल्गिद कण्ठकोकिलम् न चलसि न वदस्युदार बुद्धे
क्षितिधर चिन्तयसे महान्तमर्थम् अपिबत वसुदेवनन्दनाग्रिम् वयमिव कामयसे स्तनैर्विधर्तुम् शुष्यद्रदाकर्षिता बद सिन्तु पत्न्यगा सम्प्रत्यपास्तकमलश्रिय इष्टभर्तुः यद्वद्वयं मधुपतेः प्रणयावलोकम् अप्राप्यमुष्टहृदयाः पुरुकर्षिता स्म हंसस्वागतमस्यदापि पपयो ब्रूह्यङ्गशौरे कृता दूतं त्वानुविदाम कञ्चिदजितः स्वस्यास्त उक्तं पुरा किं वा नश्चल संहृद स्मरति तं कस्मात् भजामो वयं शौद्रालापय कामदं श्रियमृते सैवैकनिष्ठा स्त्रिया इति दृशेन भावेन कृष्णे योगीश्वरेश्वरे क्रियमाणेन माधव्यो लेभिरे परमां गतिं श्रुतमात्रोऽपि यस्त्रीणा प्रसह्याकर्षते मनः उरुगायोरुगीतो वा पश्यन्तीनां कुतः पुनः या सम्पर्यशरन् प्रेम्णा पादसंवाहनादिभिः जगद्गुरुं भर्तृबुद्ध्या तासां किं मन्यते तपः एवं वेदोदितं धर्मम् अनुतिष्ठन् सदा गतिः गृहं धर्मार्थकामानां मुहुश्चा दर्शयत्पदम् आस्तितस्य परं धर्मं कृष्णस्य गृहमेधिना आस 16,000 महिष्यश्च शताधिकम् तासां स्त्रीरत्नभूतानाम् 8 या प्रागुदाहृताः रुक्मिणीः प्रमुखा राजन् तत्पुत्राः चानुपूर्वजः एकैकस्यां 10 कृष्णो जीजनदत्पजान् आवत्यात्मनो भार्या अमोघगतिरीश्वरः तेषामुद्धाम वीर्याणाम् 18 महारथाः आसन्नुदारयशसः तेषां नामानि मे शृणु प्रद्युम्नश्चानिरुद्धश्च दीप्तिमान् भानुरेव च सामो मधुर्बृहद्भानुः चित्रभानुर्वृकोरुणः पुष्करो वेदबाहुश्च श्रुतदेवः सुनन्दनः चित्रबाहुर्विरूपश्च कवल्यग्रोध एव च एतेषामपि राजेन्द्र तनुजानां मधुद्विषः प्रद्युम्नासीत् प्रथमः पितृवद्रुक्मिणी सुतः स्वरुक्मिणो दुहितरम् उपयेमे महारथः तस्मात् सुतो अनिरुद्धः भूम्नागायुतबलान्वितः स चापि रुक्मिणः पौत्रीं दौहित्रो जगृहे ततः वज्रहरस्याभवद्यस्तु मौसलादवशेषितः प्रतिबाहुरभूत् तस्मात् सुबाहुस्तस्य चात्मजः सुबाहो शान्तसेनोऽभूत् शतसेनस्तु तत्सुतः न हि एतस्मिन् कुले जाता अदना बहुप्रजाः अल्पायुषो अल्पवीर्याश्च अब्रह्मण्याश्च जज्ञिरे यदुवंशः प्रसूतानां पुंसा विख्यातकर्मणां संख्या न शक्यते कर्तुम् अभिवर्षायुते नृप 3,00,00,000 अष्टाशीतिश्राणि च आसन्यदकुलाचार्याः कुमाराणामिति श्रुतम् संख्यानां यादवानां करिष्यति महात्मनां यत्र आयुतानामयुत लक्षेणास्ते स आहुकः देवासुराः महता दैत्तेया ये सुदारुणाः ते चोत्पन्ना मनुष्येषु प्रजादत्ता बबाधिने तन्निग्रहाय हरिणा प्रोक्ता देवाय दो कुले अवतीर्णा कुलशतं तेषाम् एकाधिकं नृप तेषां प्रमाणं भगवान् प्रभुत्वेन भवद्धरिः ये चानुवर्तिनः तस्य ववृतुः सर्व यादवाः शय्यासनाटनालाप क्रीडास्थानादिकर्मसु न विदुःसन्तमात्मानं वृष्टयः कृष्णचेतसः तीर्थं चक्रे नृपोणं यदजनियदुषु स्वसरित्पादशौचम् वित्पत्सिग्धा स्वरूपं ययुरजितपरा शीरदत्तेन्य यत्नः यन्नामा मङ्गलग्नं श्रुतमतगतितं यत्कृतो गोत्रधर्मः कृष्णस्यैतन्न चित्रं क्षितिबरहरणं कालचक्रायुध
तनूजस्य जयति जननिवासो देवकी जन्मवारो यदुवर पर्षत्वैः दोर्भिरस्यन्न धर्मं तिरचर वृजिनग्नं सुस्पित श्रीमुखेन व्रजपुरवनितावर्धय कामदेवम् इत्थं परस्य निजवर्त्मनि रक्षया तलीलातनोः तद् अनुरूप विडम्बनानि कर्माणि कर्मकशनानि यदुत्तमस्य श्रूयाद् अमुष्य पदयोरनुवृत्तिमिच्छन् मत्यः तयानुसवमेधितया मुकुन्द श्रीमत्कथा श्रवण कीर्तन चिन्तयैते तद्धामदुस्तर कृतान्त जवापवर्गम् ग्रामाद्वनं क्षितिभुजोऽप्ययोर्यदर्ताः मर्त्यस्तयानुसवमेधितया मुकुन्द श्रीमत्कथा श्रवण कीर्तन चिन्तयेते तद्धाम दुस्तर कृतान्त जवापवर्गम् ग्रामाद्वनं क्षितिभुजोऽपि ययुर्यदर्ताः इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसहस्र्यां पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे श्रीकृष्णचरितानुवर्णनं नाम 90तमोऽध्यायः इति दशमस्कन्धः उत्तरार्धः समाप्तः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।